अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुख वार्ताः। प्रधानमंत्री नरेंद्र मोदी सिक्किम राज्यस्य स्थापनायाः 50 वर्षपूर्तेः समापन समारोहे कुर्यात् सहभागिताम्। अनेकासां विकासपरियोजनानां कुर्यात् तत्र आरम्भम्। ततश्च उत्तरप्रदेश प्रवासक्रमे सायं वाराणस्यां महिला सम्मेलने अपि असौ कुर्यात् सहभागिताम्। पश्चिमबंगाल राज्ये श्वः भावि द्वितीयचरणमतदानाय निर्वाचनायोगस्य सज्जताः प्रवर्तमानाः। हिंसामुक्तनिर्वाचनाय सुदृढसुरक्षाव्यवस्थायै युज्यते समस्तशक्तिः। दिल्ली विधानसभायाः विशिष्टं सत्रम् अद्य। महिलारक्षण विधेयके विपक्षस्य समर्थनाभावे निंदा प्रस्तावं प्रस्तोतुं सन्ति सज्जताः। किर्गिस्तानस्य बिश्केक नगरे SCO इति संघाई सहयोग संघटन रक्षामन्त्रिणां समुपवेशने सहभागितां कुर्यात् रक्षामन्त्री राजनाथ सिंहः। पश्चिम एशिया संकट कारणादुत्पन्न स्थितिषु भवेत् तत्र चर्चा। ट्रम्प इत्यसौ शीर्षाधिकारिभिः सह ईरान देशेन सह युद्धस्य समापनम् अथ स्ट्रेट ऑफ हॉर्मुज़ इति सामुद्रिकमार्गस्य उद्घाटनस्य प्रस्तावे विहितवान् चर्चाम्। अराघची इत्यसौ अपि पुतिन इत्येतम् अमिलत्। खेल प्रमुख वार्तासु भुवनेश्वर हेजलवुड इत्येतयोः उत्तम कन्दुक प्रक्षेपण कौशलेन रॉयल चैलेंजर्स बेंगलुरु इति दलस्य विजयः। दिल्ली कैपिटल्स इति दलं तस्यैव क्रीडाङ्गणे 9 स्तोभैः पराभूय RCB इति दलं निर्णायिक्रीडानां सन्निकटं प्राप्तम्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी द्विदिवसीयायां सिक्किम राज्यस्य यात्रायाम् अस्ति। सिक्किम राज्यस्य स्वर्णजयन्ती समारोहस्य अवसरे प्रधानमन्त्रिणः एषः प्रवासः संकल्पितः अस्ति। अथ तत्र गंगटोक स्थिते पाल्जोर क्रीडाङ्गणे असौ 400-कोट्यधिकरूप्यकाणां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं चापि कुर्यात्। राज्ये आधारभूतसंरचना विकासस्य इमाः परियोजनाः स्वास्थ्य शिक्षा पर्यटन क्षेत्रेषु नवीनां गतिं दद्युः इति। ततः पश्चात् प्रधानमंत्री नरेंद्र मोदी अद्य प्रभृति उत्तरप्रदेशस्य द्विदिवसीय यात्रायां स्यात्। तत्रासौ वाराणस्यां महिला सम्मेलने सम्मिलितः भवेत्। अथ तत्र 50-उत्तर-63-शतकोटिरूप्यकाणां विकासपरियोजनानामपि शुभारम्भं कुर्यात्। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी पश्चिम बंगाल राज्ये नैर्वाचनिक संगरे बैरकपुर इत्यत्र विजय संकल्प सभां संबोधितवान्। असौ स्मारितवान् यत् 57-अधिक-18-शततमे वर्षे जाते युद्धे बैरकपुर क्षेत्रेण महत्वपूर्णा भूमिका निर्व्यूढा आसीत्। अनेन भारतं स्वकीये प्रथमे स्वतन्त्रता संग्रामे दृढताम् अवाप्नोत्। असौ कथितवान् सैषा भूमिः अधुना पश्चिम बंगाल राज्ये परिवर्तनपरं मार्गं प्रशस्तं करोति। प्रधानमंत्री तत्र उक्तवान् यत् समग्रः देशः पूर्वोत्तरक्षेत्रस्य विकासस्य साक्षीभूतः अस्ति। तत्रैव पश्चिम बंगाल राज्यम् ऐतिहासिक परिवर्तनार्थम् अपि सज्जम् अस्ति। जब पूर्वी भारत आगे बढ़ेगा, पूर्व का उदय होगा, तो देश आगे बढ़ेगा। बीते समय में अंग यानी बिहार ने कमल खिलाया है, कलिंग यानी ओडिशा ने कमल खिलाया है, अब बंग यानी बंगाल की बारी है।
और यहां जो माहौल मैं देख रहा हूं, इस बार बंगाल में भी कमल खिलना तय है। अंग बंग और कलिंग, इस स्त्री शक्ति का भरोसा बीजेपी पर है। प्रधानमंत्री नरेंद्र मोदी तत्रैव कथितवान् एकतस्तु बैरकपुरे उद्योगाः क्रमशः पिधीयमानाः सन्ति, अपरतः टीएमसी इत्येतस्य दलस्य असामाजिकतत्त्वेभ्यः वृत्तिप्रदातारः विस्फोटकनिर्मात्रे समवायाः विकस्यमानाः सन्ति। राज्ये भाजपा दलस्य प्रशासने आगते सति एतादृशैः सर्वैः अपि दुष्टैः पलायनं करणीयं भविष्यति। पश्चिम बंगाल राज्ये विधानसभा निर्वाचनक्रमे द्वितीयस्य अन्तिमस्य च चरणस्य कृते प्रचाराभियानं गतसायम् अवसितम्। अवधातव्यमस्ति यत् एतस्मिन् चरणे 240 निर्वाचनक्षेत्रेषु श्वः अर्थात् एप्रिल मासस्य 9 दिने मतदानं भविष्यति। द्वितीयचरणे संकल्पितेषु विधानसभा क्षेत्रेषु कोलकाता उत्तर, कोलकाता दक्षिण, हावड़ा, नदिया उत्तर 24 परगना, दक्षिण 24 परगना, हुगली, पूर्व बर्धमान इत्येते 8 जनपदाः अन्विताः सन्ति। द्वितीयचरणे 48,1400 प्रत्याशिनः नैर्वाचनिकसङ्करे स्पर्धन्ते। निर्वाचनायोगेन एतस्मिन् क्रमे सुरक्षायाः दृढा व्यवस्था कृता अस्ति। तत्रैव द्वितीयचरणमतदानार्थम् इतोपि 11 संख्याकानाम् आरक्षिपर्यवेक्षकाणां नियुक्तिरपि जाता अस्ति। पश्चिमबङ्गालराज्ये प्रथमचरणागते मतदाने एप्रिल मासस्य 23 दिनाङ्के मतदानप्रतिशतं 93.19 मितम् अंकितं गतम् आसीत्। सम्प्रति 4 राज्येषु असम, केरलं, तमिलनाडु, पश्चिम बंगालेषु एकस्मिन् च केन्द्रशासितप्रदेशे पुदुच्चेरी इत्यत्र मतगणना मे मासस्य 4 दिनाङ्के नियता अस्ति। दिल्ली विधानसभायाः एकदिवसीयं विशेषसत्रम् अद्य प्रातः 11 वादने आयोज्येत। सत्रावधौ महिलारक्षणविधेयके अपि चर्चा जायेत इति सम्भावना अस्ति। इतः पूर्वं सोमवासरे उपराज्यपालवर्यस्य स्वीकृतेः अनन्तरम् अष्टम्याः विधानसभायाः पञ्चमं सत्रं समारब्धं कर्तुम् अधिसूचना प्रकाशितं गता आसीत्। तत्रैव दिल्ल्याः विधानसभाध्यक्षः विजेन्द्र गुप्ता इत्यसौ अपि विज्ञापितवान् यत् उपराज्यपालवर्येण अष्टम्याः विधानसभायाः चतुर्थसत्रस्य तत्कालप्रभावेण सत्रावसानम् उद्घुष्टम्। अनेन औपचारिकादेशेन सहैव प्रवर्तमानानि सत्राणि समाप्तानि अभवन्। एकदिवसीय विशेषसत्रार्थं दिल्ली विधानसभा सचिवालयद्वारा सर्वाः आवश्यकव्यवस्थाः अपि पूर्णाः कृताः सन्ति। रक्षामन्त्री राजनाथ सिंह शंघाई सहयोग संघटनान्तर्गतं रक्षामन्त्रिणाम् उपवेशने सहभागितां कर्तुं किर्गिस्तान राजधानीं बिश्केक इत्यत्र सम्प्राप्तः। अवधातव्यं यत् शंघाई सहयोग संघटन सदस्येषु भारत, रशिया, चीन, कजाकिस्तान, किर्गिस्तान, पाकिस्तान, ताजिकिस्तान, उज्बेकिस्तान, ईरान, बेलारूस इत्येते देशाः सम्मिलिताः सन्ति। बिश्केक इत्यत्र अद्य प्रभृति आयोज्यमाने एतस्मिन् सम्मेलने संघटनस्य सदस्यदेशानां रक्षामन्त्रिणः सुरक्षासम्बद्धेषु अनेकेषु प्रकरणेषु चर्चां कुर्युः। रक्षामन्त्रालयस्य अनुसारम् एतस्मिन् सम्मेलने अन्ताराष्ट्रियस्तरे शान्तिस्थापनार्थम्, आतङ्कवादनिराकरणार्थं, परस्परं रक्षासहयोगसंवर्धनार्थं च गम्भीरा च चर्चा जायेत। लद्दाख इति केन्द्रशासितप्रदेशे अधुना जनपदद्वयस्य अपेक्षया 7 जनपदाः स्युः। तत्र नवीनानां 5 जनपदानाम् अधिसूचना प्रकाशिता अभवत्। ते च 5 जनपदाः सन्ति नुब्रा, शाम, चांगथांग, जांस्कर, द्रास इति। एवं एतान् लेह, कारगिल इति 2 जनपदयोः सम्मिल्य जनपदसंख्या 7 जायते। इमां सूचनां स्वयं उपराज्यपालः विनयकुमारः सक्सेना इति स्वकीये सामाजिके सञ्चारपटले एक्स इत्यत्र प्रकाशितवान्। असौ एतत् लद्दाख केन्द्रशासितप्रदेशाय ऐतिहासिकं दिनम् अपि उद्घुष्टवान्। इंदिरा गांधी राष्ट्रीय कला केन्द्रस्य जनपद संपदा इति प्रभागेन जानपद श्रृंखलायाः अंतर्गतं आवर कॉन्स्टिट्यूशन आवर प्राइड अर्थात् अस्माकं संविधानम् अस्माकं गौरवम्
इति संस्कृतभाषायां च इत्येतस्य पुस्तकस्य लोकार्पणम् अथ विमर्शः अभवत्। एतदवसरे विशिष्टातिथिभिः, शिक्षाविद्भिः, विचारकैश्च भारतीयसंविधानस्य आत्मा, तस्य मूल्यानि, परिवर्तमानसमये तदीयप्रासङ्गिकतां च आश्रित्य विचाराः अभिव्यक्ताः। एतदायोजनं न केवलं पुस्तकलोकार्पणस्य आसीत्, अपि तु संविधानं प्रति जागरूकतायाः, दायित्वस्य सगर्वं पुनस्स्मारणस्य सशक्तप्रयासोऽपि स्थितः। प्रसिद्धव्यापारिणम् एलन मस्क इत्येतं ChatGPT इत्येतस्य निर्माणीम् ओपन AI इत्येतां च अन्तरा सैन् फ्रान्सिस्को इत्येतस्य न्यायालये विधिविवादसङ्घर्षः आरब्धः। न्यायपीठस्य चयनेन सहैव एतस्य वादप्रकरणस्य आरम्भः अभवत्, यस्मिन् मस्क इत्यनेन ओपन AI इति निर्माणी विश्वासघाताय आक्षिप्ता। तदीयकथनमस्ति यत् निर्माण्या जनकल्याणाय कार्यकरणस्य स्वकीयं पूर्वतनं वचनं ध्वस्तं। 15-द्विसहस्रतमाब्दे मस्क इत्यमुना एतस्याः प्रयोगशालायाः निर्माणाय महद्धनं प्रदत्तमासीत्, किन्तु अधुना निर्माणी मात्रं लाभसङ्ग्रहणे रता अस्ति। एते सर्वेपि आक्षेपाः ओपन AI इत्यनया असत्याः कथिताः। तया उक्तं यत् मस्क इत्यसौ केवलं स्वस्य अभिमानस्य ईर्ष्यायाः च कारणेन एतत् सर्वं करोति। एतस्मिन् समस्तविवादे न्यायाधीशः यवोन् गोन्जालेस् रोजर्स् इत्यसौ मे मासस्य मध्यदिनानि यावत् स्वं निर्णयं श्रावयेदिति। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः ट्रम्प इत्यसौ शीर्षाधिकारिभिः सह ईरानदेशेन सह युद्धस्य समापनं कर्तुम् अथ स्ट्रेट ऑफ हॉर्मुज़् इति सामुद्रिकमार्गस्य उद्घाटनपरे प्रस्तावे चर्चां विहितवान्। तत्रैव ईरानदेशस्य विदेशमन्त्री अब्बास् अराघची इत्यसौ सेंट पीटर्सबर्ग इत्यत्र रशिया देशस्य राष्ट्रपतिना व्लादिमीर् पुतिन् इत्यनेन सह अपि मेलनं विहितवान्। असौ विज्ञापितवान् यत् तेहरान इत्येतत् संयुक्तराज्यामेरिकादेशेन सह वार्तां पुनः समारब्धुं विचारं कुर्वदस्ति। अथ खेलवार्तासु IPL 2026 इति प्रतियोगितायां दिल्ली कैपिटल्स दलं पुनरपि पराभूतम्। सोमवासरे रात्रौ क्रीडितायां स्पर्धायां RCB इति दलं कैपिटल्स इति दलं तस्यैव क्रीडाङ्गणे 9 स्तोभैः पराभूतम्। स्पर्धायां भुवनेश्वर हेजलवुड इत्येतयोः उत्तमकन्दुकप्रक्षेपणकौशलेन रॉयल चैलेंजर्स बेंगलुरु इति दलस्य विजयः अभवत्। एतेन जयेन RCB इति दलं निर्णायकक्रीडानां सन्निकटं प्राप्तमस्ति। एतद्वार्तासंस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।